अथ गङ्गालहरी। जले पीते पीते मनसि च शुचित्वं जनकजाभिरामे श्रीरामे मतिरिति भवेस्मिन्नपि भवेत्। सुमूर्धन्ये मूर्धन्यनिमिषपुषो बिभ्रति च यत् स सोमे सोमे सत्यविकुलललामे यदभवत्। गङ्गे गङ्गे यतो ये नगमपरमिमं चांहसां सङ्घमन्ते भङ्गैर्भङ्गैरुपेतं कलयसि कलयेस्ते कियच्चेत्यवेमि। वातैर्वातैः सुपृक्तैरलमलममले स्पर्शमात्रेण गात्रे याने यानेन वाञ्छा हरिपुरवसतेर्नो बहुत्वे किमान्ध्यम्। न गाङ्गे गाङ्गेयस्फुरदतुलवर्णार्णसि विधेः विपाके पाके हृति पदमपेक्ष्यं दृगुपगे। अपारे पारेष्ये सत इति हरेरङ्घ्रिलसितम् न काले काले तं पदमधिभुदिष्यान्निजतुलम्। न नौका नौकार्ज्या हरिपदरतेस्त्वत्पदरतेः प्रचेतश्चेतस्के भवति भवसिन्धोश्च तरणे। न मातर्मातस्ते विषमधिषणा स्याद्यदि नुतिम् जनैर्यायाद्यायादिति वदसि मे ते स च समः। सदैवं दैवं मे तनुजनुष इत्यम्बनवदेः स गाङ्गेयो गेयो भवति तनुभो भाग्यसदसि। न दायादायादाः सुदति सुदतीं मत्प्रमुखिनः सदारो दारास्ते तु च इत उदारे दिशदृशम्। न च स्कन्दस्कन्दाभिधतु चिवचो मे तव सदा निवासे वासेर्हो न स भवति षाण्मातुर इति। कुमारे मारेर्ष्याननुगुणगणे लक्ष्यललने न मोहं मोहं नो भज कुरु च कुर्वे मयि कृपाम्। न यज्ञे यज्ञे धीर्न भवति भवत्यावनकणे शुभाप्तेर्भाप्तेर्वा घटक इति लब्धे त्रिपथगा। ससन्दर्भे दर्भे सति परगतेरेकमयनम् गुणोपेते पेते गुणत इति दिश्या निजसुखम्। न जाने श्रीजानेश्चरणमखिलं त्वत्पितृमुखम् निरीक्ष्यारीक्ष्याणां पदमधिभुनैवास्मि विपदाम्। इतीवातीवाति प्रगुणवचसां शुद्धमनसां कृपापात्रं पात्रन्तररहित इत्यम्ब कुरुगाम्। भवत्तीरे तीरे सुघटय कुटीरे निवसतिम् लसन्नीरे नीरे जनदुरितदूरीकृतिरुचिम्। न भोगे भोगेच्छां हरिपदतुलस्यन्न मुखरे निदेशे देशे मां जननि वसतां धेहि च सताम्। तवामोदं मोदं मरुदुपगमाघ्राय विमदः प्रसूनान्तर्नान्तर्मम मृगमदस्येति समृगः। पराभूतो भूतोपम उरुचरन्नध्वनिमरुद्वरे दृष्टे दृष्टे किमिति हठतो भूदिति शठः। अनीरे वानीरे कुशशकुनिजन्मादिदिश मे सदा यत्ते यत्ते मयि यदि मता ते च ममता।
रहो मे होमेनाप्युचितरचितेनापि च सता क्वचित्ते चित्तेऽहं वरमपरमस्मान्न हि वृणे न निर्वाणं वाणं त्वितर इति निर्वाणमिव मे शुभोदे भोदे वित्रिनयनजटाजूटघटिते न देहे देहे चेज्जननि जनयेर्मज्जनमिदं सहस्रैर्हस्रैर्वा सह न किमपीच्छामि वरदे न नादेयं देयं तव भवति दुष्कर्म भरतः सुसौभाग्ये भाग्येनधिकृत इति प्रेक्ष्य वद माम् ततो मान्यं मान्यत् सकलमकलङ्कं फलमियां न वाचा वाचारादमृतनयने तेऽस्त्यविदितम् न योग्यो जो योग्यो भवति भवतोपाङ्ग इति चेत् उपायो नापायोत्तरण इदमर्थान्न हि परः विना नाथे नाथे जलधिदयिते विष्णुविलसन्नखाज्जाते जाते स्मृतित इति जीवामि जगति नमस्ते मस्तेनाकृशिशिवलसन्मस्तकमणे निजस्थानस्थानासि करकिसलं नार्पयसि यत् नयोपेतापेतापनय सुगुणानो तव गुणः स्वतो दोषा दोषाकरसह निवासस्य महिमा सुपादे पादे ते पतित इति नो ह्यः समतया पयोधे योधेनापि तु पितुरुपास्यः क इति ते विवादे वादेलं न भवसि पिशाचेश्वर शिरो विलासो लासो यन्मयि मनस इत्थं समुचितः वृथा प्रेष्यः प्रेष्यस्त्वहमिह न गङ्गे तव पुरा पुरा राते रातेस्त्वदधिपतिसेतो रघुपतेः सति स्मारं स्मारं तदनुग इतीष्टे कुरु कृपाम् स रामो रामोऽस्तीत्यह न तव भीतिर्भवति किम् प्रपीता पीताहं महिमिति च राजर्षिपतिना न तत्त्वं तत्त्वं तेन भवति भवाहम्युरधिभू दया दृष्टे दृष्टेर्वदन विषयोगस्त्यमुनिपो न विप्रो विप्रोऽहं भव विभवदा किं लघुगिरा गभीरे भीरेष्यायमसहजया स्नेहसहितेत्यभिप्रेत प्रेतप्रवरनगरीयापनमतिः इति त्वं तद्विरहसहिता तत्पितृकरा विलोके लोके मज्जति कृतकृपासीरिति धुता युते स्वैरं स्वैरं जनजनककार्यैर्जननिते विचारे चारे मय्यनितरगतौ कः प्रतिवदः स्वकौकः कौकस्विन्यहमुपगतः सज्जनजनिः कृपायोग्यो योग्यो रसिकसरसासीति सुगुणे जनावानावालं मितमपि मितद्रुम्नतरितुम् गुणापारे पारे चरणशतपत्रच्छदधृतिः भवाब्धेरेवाब्धे रमणिरमणीये परतटम् यतो याता तमपि च न याचे तव बलात् गिरिः क्षुब्धो क्षुब्धोदितिजदितिजैः साकमिति मे दयादो यादोऽग्र्याकुलकलशवार्धौ मथनकृत् वृतान्याये न्याये सहज विषमासीद्यदमृतम्
त्वभिप्रायः प्रायस्तदधिरसनं नो तव जलम् दधीचोधीचौर्यादमरवरतोऽस्नाप्यसुगते कृतोऽयं तोयं ते पविरविपपक्षैकदलनः अरोषे रोषेणाचलकुलमघाद्रिंश्च दलयन् महो देहो देवि द्विजसमवनं रातिसुगतिम् परागो रागोत्का भवनगणनीयं यदसि मे सुविप्राप्या भवसि जननी नीतित इति शुभोत्कण्ठे कण्ठे पतित इति होज्झामि स कथम् प्रजाते जातेर्ष्या पितरमतुदत्संस्मर कथाम् उदारे केदारे जलदनिकरो राति च जलम् न सस्ये सस्येनादिविप उपपाति भजति किम् कृपापाङ्गो यदि भवति तेऽन्यो मयि पतन् तथा बाले बालेन्द्वनुगतसुसद्मन्यसि न किम् अये गङ्गोत्तुङ्गे जलधिललने विष्णुनखजे न भोगे भोगे ते स्वरपग इलालङ्कृति कृते विदे देवि स्यामे मुद इति वदन् मातरनिशम् स्मरन् गायन् नृत्यन्न विगलधियां मङ्गलमहम् मुखच्छायाच्छाया न पुनरुपगो जह्नुरिति किम् तवार्ता वार्तायाः कलशज उपायानिति पते न दक्षो दे बहुमुखि विनोदेति चतुरा तरङ्गैरङ्गैरस्वजत युवयोरस्तु समुदे नवानुप्रासो यत्सुपदपदवीनापि चरसो नवालङ्कारोऽस्यां फणितिरपि वा फाणितसमा तथापीयं यच्छ्रीहरिचरणजास्तोत्रलहरी छलाद्धर्याह्वाढ्यायति विरचितेत्यस्तु रुचिता इति श्री सत्यधर्मतीर्थ विरचिता गंगालहरी। अथ गंगालहरी। जले पीते पीते मनसि च शुचित्वं जनकजाभिरामे श्रीरामे मतिरिति भवेस्मिन्नपि भवेत्। सुमूर्धन्ये मूर्धन्यनिमिषपुषो बिभ्रति च यत् स सोमे सोमे सत्यविकुलललामे यदभवत्। गङ्गे गङ्गे यतो ये नगमपरमिमं चाम्हसां सङ्घमन्ते भङ्गैर्भङ्गैरुपेतं कलयसि कलयेस्ते कियच्चेत्यवेमि। वातैर्वातैः सुपृक्तैरलमलममले स्पर्शमात्रेण गात्रे याने यानेन वाञ्छा हरिपुरवसतेर्नो बहुत्वे किमान्ध्यम्। न गाङ्गे गाङ्गेयस्फुरदतुलवर्णार्णसि विधेः विपाके पाके हृति पदमपेक्ष्यं दृगुपगे। अपारे पारेष्ये सत इति हरेरङ्घ्रिलसितं न काले काले तं पदमधिभुदिष्यान्निजतुलम्। न नौका नौकार्ज्या हरिपदरतेस्त्वत्पदरतेः प्रचेतश्चेतस्के भवति भवसिन्धोश्च तरणे।
न मातर्मातस्ते विषमधिषणा स्याद्यदि नुतिं जनैर्यायाद्यायादिति वदसि मे ते स च समः सदैवं दैवं मे तनुजनुष इत्यम्बनवदेः सगाङ्गेयो गेयो भवति तनुभो भाग्यसदसि न दायादायादाः सुदति सुदतीं मत्प्रमुखिनः सदारो दारास्ते तु च इत उदारे दिशदृशम् न च स्कन्दस्कन्दाभिधतु चिवचो मे तव सदा निवासे वासेर्हो न स भवति षाण्मातुर इति कुमारे मारेर्ष्याननुगुणगणे लक्ष्यललने न मोहं मोहं नो भज कुरु च कुर्वे मयि कृपाम् न यज्ञे यज्ञेधीर्न भवति भवत्यावनकणे शुभाप्तेर्भाप्तेर्वा घटक इति लब्धे त्रिपथगा ससन्दर्भे दर्भे सति परगतेरेकमयनम् गुणोपेते पेते गुणत इति दिश्या निजसुखम् न जाने श्रीजानेश्चरणमखिलं त्वत्पितृमुखम् निरीक्ष्यारीक्ष्याणां पदमधिभुनैवास्मि विपदाम् इतीवातीवाति प्रगुणवचसां शुद्धमनसां कृपापात्रं पात्रन्तररहित इत्यम्ब कुरुगाम् भवत्तीरे तीरे सुघटय कुटीरे निवसतिम् लसन्नीरे नीरे जनदुरितदूरीकृतिरुचिम् न भोगे भोगेच्छां हरिपदतुलस्यन्न मुखरे निदेशे देशे मां जननि वसतां धेहि च सताम् तवामोदं मोदं मरुदुपगमाघ्राय विमदः प्रसूनान्तर्नान्तर्मम मृगमदस्येति समृगः पराभूतो भूतोपम उरुचरन्नध्वनिमरुद्वरे दृष्टे दृष्टे किमिति हठतो भूदिति शठः अनीरे वानीरे कुशशकुनिजन्मादिदिश मे सदा यत्ते यत्ते मयि यदि मता ते च ममता रहो मे होमेनाप्युचितरचितेनापि च सता क्वचित्ते चित्तेऽहं वरमपरमस्मान्न हि वृणे न निर्वाणं वाणं त्वितर इति निर्वाणमिव मे शुभोदे भोदे वित्रिनयनजटाजूटघटिते न देहे देहे चेज्जननि जनयैर्मज्जनमिदम् सहस्रैर्हस्रैर्वा सह न किमपीच्छामि वरदे न नादेयं देयं तव भवति दुष्कर्म भरतः सुसौभाग्ये भाग्येनधिकृत इति प्रेक्ष्य वद माम् ततो मान्यं मान्यत् सकलमकलङ्कं फलमियाम् न वाचा वाचारादमृतनयने तेऽस्त्यविदितम् न योग्यो जो योग्यो भवति भवतोपाङ्ग इति चेत् उपायो नापायोत्तरण इदमर्थान्न हि परः विना नाथे नाथे जलधिदयिते विष्णुविलसन्नखाज्जाते जाते स्मृतित इति जीवामि जगति नमस्ते मस्तेनाकृशिशिवलसन्मस्तकमणे निजस्थानस्थानासि करकिसलं नार्पयसि यत् नयोपेतापेतापनय सुगुणानो तव गुणः
स्वतो दोषाकरसहनिवासस्य महिमा सुपादे पादे ते पतित इति नो ह्यः समतया पयोधे योधेनापि तु पितुरुपास्यः कैति ते दिवादेवादेनं न भवसि पिशाचेश्वरशिरो विलासो लासो यन्मयि मनस इत्थं समुचितः वृथा प्रेष्यः प्रेष्यस्त्वहमिह न गङ्गे तव पुरा राते रातेस्त्वदधिपतिसेतो रघुपतेः सति स्मारं स्मारं तदनुग इतीष्टे कुरु कृपां स रामो रामोऽस्तीत्यह न तव भीतिर्भवति किम् प्रपीता पीताहं महिमिति च राजर्षिपतिना न तत्त्वं तत्त्वं ते न भवति भवाहं युरधिभू दया दृष्टे दृष्टेर्वदनविषयोगस्त्यमुनिपो न विप्रो विप्रोऽहं भवविभवदा किं लघुगिरा गभीरे भीरेष्यायमसहजया स्नेहसहितेत्यभिप्रेत प्रेतप्रवरनगरीयापनमतिः इति त्वं तद्विरहसहिता तत्पितृकरा विलोके लोके मज्जति कृतकृपासीरिति धुता युते स्वैरं जनककार्यैर्जननि ते विचारे चारे मय्यनितरगतौ कः प्रतिवदः स्वकौकः कौकस्विन्यहमुपगतः सज्जनजनिः कृपायोग्यो योग्यो रसिकसरसासीति सुगुणे जनावानावालं मितमपि मितद्रुम्नतरितुं गुणापारे पारे चरणशतपत्रच्छदधृतिः भवाब्धेरेवाब्धेरमणिरमणीये परतटं यतो यातायातातमपि च न याचे तव बलात् गिरिः क्षुब्धोदितिजदितिजैः साकमिति मे दयादो यादोग्र्याकुलकलशवार्धौ मथनकृत् वृतान्याये न्याये सहजविषमासीद्यदमृतं त्वभिप्रायः प्रायस्तदधिरसनं नो तव जलम् दधीचोधीचौर्यादमरवरतोऽस्नाप्यसुगते कृतोऽयं तोयं ते पविरविपपक्षैकदलनः अरोषे रोषेणाचलकुलमघाद्रिंश्च दलयन् महो देहो देवि द्विजसमवनं रातिसुगतिम् परागो रागोत्का भवनगणनीयं यदसि मे सुविप्राप्या भवसि जननीनीतित इति शुभोत्कण्ठे कण्ठे पतित इति होज्झामि स कथम् प्रजाते जातेर्ष्या पितरमतुदत्संस्मर कथाम् उदारे केदारे जलदनिकरो राति च जलम् न सस्ये सस्येनादिविप उपपाति भजति किम् कृपापाङ्गो यदि भवति तेऽन्यो मयि पतन् तथा बाले बालेन्द्वनुगतसुसद्मन्यसि न किम् अये गङ्गोत्तुङ्गे जलधिललने विष्णुनखजे न भोगे भोगे ते स्वरपग इलालङ्कृति कृते विदे देवि स्यामे मुद इति वदन्मातरनिशम्
स्मरन् गायन् नृत्यन्न विगलधियां मङ्गलमहम् मुखच्छायाच्छाया न पुनरुपगो जह्नुरिति किं तवार्तावार्तायाः कलशज उपायानिति पते न दक्षो दक्षोदे बहुमुखि विनोदेति चतुरा तरङ्गैरङ्गैरस्वजत युवयोरस्तु समुदे न वानुप्रासो यत्सुपदपदवीनापि चरसो न वालङ्कारोऽस्यां फणितिरपि वा फाणितसमा तथापीयं यच्छ्रीहरिचरणजास्तोत्रलहरी छलाद्धर्याह्वाढ्यायति विरचितेत्यस्तु रुचिता इति श्रीसत्यधर्मतीर्थविरचिता गङ्गालहरी।